आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्यूयं हठाद्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। शास्त्रदृष्ट्या तूपदेशो वामदेववत्। अत्र वामदेवः वामदेववत् इत्यत्र दृष्टान्तः वर्तते। शास्त्रदृष्ट्या तूपदेशो वामदेववत् दृष्टान्तः वर्तते। दृष्टान्तः वर्तते इन्द्रः। इन्द्रस्य परमेश्वरत्वम् उपास्यं यद्वा इन्द्रः आत्मानं यथा जानाति तस्य वा उपास्यत्वम् एवं प्राप्यते। इंद्रादिपदवाच्यः परमेश्वरः प्राज्ञोऽस्मि प्राणोऽस्मि प्राज्ञात्मा इत्यादिवत् इन्द्रः यथा स्वात्मानं जानाति तम् उपास्व इत्यस्मिन् शास्त्रार्थः वर्तते। शोभनम् जी। जी स्वामी चरण। शोभनं न वा? एवं एवं शास्त्र। अच्छा, तो अनेन जीवेनात्मनानुप्रविश्य नाम रूपे व्याकरवाणी इत्यादि शास्त्र दृष्ट्या उपदेशः सर्वशब्दवाच्यत्वात् परमेश्वरस्य स्वशरीरगतया स्वशब्दवाच्यं परमेश्वरम् एव उपास्यत्वेन उपदिष्टवान् इन्द्रः न तु आत्मनः इन्द्रस्वरूपस्य। अतः इन्द्रशब्देन उपदेशः परमेश्वरस्य दृष्टान्तम् आह वामदेववत्। अस्य शिवार्कमणिदीपिकायाम् अप्पय्यदीक्षितः ब्रवीति यत् चतुर्थे सारवात्म्यं चतुर्थाध्याये प्रदीपवद आवेशः। कस्मिंश्चिदेकदेशे प्रज्वालितः प्रदीपस्य आलोकः यथा सम्पूर्णं कक्षं व्याप्नोति एवमेव तदपश्यत् तदभवत् प्रजासु इति श्रुत्युदाहरणपूर्वकं प्रदर्शयिष्यते। तत्कृता सर्वत्र भोग्यभोक्तृरूपे प्रपञ्चे अहं बुद्धिः मुक्तिदशायाम् अपि अनुवर्तमाना तत्रैव विकारावर्ती तथा हि स्थितिम् आह इत्यादिभिः। अच्छा, अत्र मोक्षविषये आगमिकानां मोक्षः भवति अस्मात् किमपि विशिष्टं। जगद्व्यापारवर्ज्यः मोक्षः न भवति आगमिकानाम्, अपि तु परमेश्वर सदृशः वैभव एव भवति मोक्षः इत्यपि अस्माभिः विचारितम्। अत्र अर्जुनाय स्वयं साक्षात् दत्तवान् इदमुत्तमम् इति वचनं च संगच्छते। ननु केषु केषु च भावेषु तत्र अर्जुनस्य महाभारते आख्यानं महाभारतीयम् आख्यानम् अनेन अप्पय्यदीक्षितेन प्रस्तुतम्। यत् इदानीं भगवन्तं कृष्णं शिवबुद्ध्या अर्जुनः उपासीनः आसीत् तदानीं स कैलासं गत्वा पश्यति यत् अर्जुनाय कृष्णाय यत्किमपि तेन समर्पितं तत् कैलासे भगवती शिवाय अर्पितम् आसीत्। तो एवं कृष्णस्य सम्पूर्णस्य अत्र महातात्पर्यं शिवे तत्र शिवस्य स्वयमेव ऋषिकेशः प्रीत्योवाच सनातनं गच्छ गच्छ सुखं स्थानं न शोकं कर्तुमर्हसि भजस्व परया भक्त्या शरण्यं शरणं शिवम् इति कौर्मे अर्जुनः शिवभक्तौ शिवोपासनायां दीक्षितः तत्र केन ऋषिकेशः भगवतः विष्णुना अर्जुनः शिवोपास्तौ दीक्षितः। तत्रैव ईश्वरगीतान्ते नारायणोऽपि भगवान् देवकी तनयो हरिः
अर्जुनाय स्वयं साक्षात् दत्तवान् इदमुत्तमं ननु केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया इति अर्जुनेन पृष्टः भगवता मनमना भवमदभक्ता तत्र मनमना यतो हि कृष्णस्य आत्मा भगवान् शिवः शिवस्य हृदये विष्णु विष्णोस्य हृदये शिवः मनमना इति पदेन दीक्षितस्य मते मनमना इति वदतः भगवतः श्रीकृष्णस्य शिव एव अभिप्रायः। क्यों जी श्रवणम्? जी स्वामी शरण। दिव्यं ददामिति तक्षुः पश्य मे योगमैश्वरं तमेव चाद्यपुरुषं प्रपद्ये यतः प्रवृत्तिप्रसृता पुराणी कथं विद्यामहायोगिन् त्वां सदा परिचिन्तयन् योगेश्वर ततो मे त्वं दर्शयात्मानमप्ययम् इति एवम् उक्त्वा ततो राजनमः योगीश्वरो हरिः तत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः इति गीतामनातासु कृष्णार्जुनसंशयोक्तिषु कृष्णस्य योगवत्तस्य प्रतिपादितत्वमेव प्रतिपादत्वेन परं हि ब्रह्म कथितं योगयुक्तेन तन्मया इति अनुगीतारम्भे कृष्णेनैव योगमास्ता शिवयोगमास्ताय मया गीतोपदेशः कृतः इत्युक्तेन विभूत्यदः उभयविभूति अध्याये कृष्णेन इत्यादिनाम् अहं विष्णुः आदित्यानाम् अहं विष्णुः और रुद्राणाम् अस्मि शंकरः इत्यादि अन्योन्यस्य अन्योन्यात्मकत्वं प्रतिपादितम्। मयैवैते निहिता पूर्वमेव निमित्तमात्रं भवसव्यसाचिन् इति विपक्षाणां प्रत्यक्षहननात् प्रागेव स्ववीर्यप्रभावनिहतत्वम् उपवर्ण्य समयान्तरे स्वरूपम् आस्थितेन तेन मोक्षधर्मेषु पार्थं प्रति एव निहतं मया निहतास्त्वैव पूर्वत्वं हतवान् इति वैपुन् अप्रमेयप्रभावं त्वं देवदेवम् उमापतिं भजस्व नित्यं प्रयतो विश्वेशं हरमव्ययम् इति तेषां शिववीर्यप्रभावनिहितत्वोपदेशे गीतासु अप्राकृतगुणचरितोपदेशस्य सर्वस्यापि पराहं भावगृहीत शिवविषयत्वस्य व्यक्तीकृतत्वेन च गीतायाः कार्ष्ण्येन शिवविषयत्वस्य अवश्याप्युपगन्तव्यत्वात् च तस्मात् कृष्णस्य मनमना भव इत्यादि वचनं शिवदृष्ट्या एव। तो एतावता मनमना भव मदभक्तो मद्याजी मां नमस्कुरु इत्यस्य मनमना यतो हि मनमनः इन्द्रस्य अहमिन्द्रः प्राज्ञोऽस्मि प्राणात्मा प्राणोऽस्मि प्राज्ञात्मा इन्द्रः तं मामुपास्व इत्यादिवत् मनमना भवमदभक्तो मद्याजी मां नमस्कुरु इति ममगारस्य शिव एव अर्थः इति अप्पय्यदीक्षितस्य मतं वर्तते। तथा च ब्रह्मदृष्ट्या वामदेव सार्वात्म्योपदेशवद इन्द्रोपास्यत्वोपदेशो युक्त इत्यर्थः। इन्द्रोपास्तो इन्द्रस्योपास्तौ तत्र निषेधः यद्यपि नास्ति। इन्द्रोपास्तिः नाम इन्द्रोपास्तिर्भवति तत्र अप्रतिरथसूक्तादौ अस्माकं रामस्कैः अध्ययनागतः क्वचित् व्यापृताः सन्ति स्वामी चरणः। अच्छा तत्र अप्रतिरथसूक्ते रक्षार्थे वा रक्षार्थम् अपि यत इन्द्र वयामहे ततो नो अभयं कृति भयत्राणादीनां कृते अपि इन्द्रस्य उपास्यत्वं यावत्तु यथावत् वर्तते किन्तु प्रज्ञातजीवभावस्य इन्द्रस्य उपास्यत्वं नास्ति। बन्धः न बद्धो न शिला तारयेत् नौका सन्तारयेत् शिलाम् वर्तते न बद्धः मोचयेत् देवी मुक्तः बद्धं प्रमोचयेत्। तो स्वतः जीवः बद्धः कर्ता भोक्ता संसारी सुखी दुःखी तो स अन्यान् उपकर्तुं न शक्नोति। येषां जीवानां प्रज्ञातजीवभावः इन्द्रस्य उपास्यत्वं वरं प्रयोजनान्तरम् उद्दिश्य वरं सफलं स्यात् किन्तु इन्द्रस्य मोक्षार्थं
परमपुरुषार्थ पुरुषार्थावाप्त्यर्थम इंद्रस्य उपास्यत्वं नास्ति किन्तु इंद्रः स्वात्मानं प्राणात्मा प्राज्ञात्मा इत्यादिवत् यथा स्वात्मानं जानाति तस्यैव उपास्यत्वम्। अस्मिन् शास्त्रे उपासना समुच्चयः एव प्राधान्येन वर्तते। यद्यपि अस्मात् तत्र पुरुषार उपासना अपि कर्म इव मनोव्यापार इव भवति। नैदं यदिदम् उपास्यते इत्यादि वेदान्तिभिः उपास्य ब्रह्मणः जिज्ञास्य ब्रह्मणा किमपि न्यूनत्वम् एव तावत् प्रतिपाद्यते। उपासनाश्रितो ब्रह्म जाति उपासनाश्रितो धर्मः जाते ब्रह्मणि वर्तते। प्रागुत्पत्ते रजं सर्वं तेनासौ त्रिगुणः स्मृतः। तो तस्य कार्पण्यम् उपास्य ब्रह्मणः परिशीलयितुः किमपि कार्पण्यं प्रतिपाद्यते गौडपादाचार्य स्वामिना। किन्तु उपास्य ब्रह्मणः अस्मिन् शास्त्रे पुरा अनेन सम्बन्धाविधेय प्रयोजन इत्यस्मिन् प्रोक्तं पूर्वमीमांसायाः आराधनापरत्वम्, उत्तरमीमांसायाः आराध्यपरत्वं। तर्हि उभयोः अन्योन्य किं समर्पकत्वं पूर्वमीमांसायाः उत्तरमीमांसायां समर्पकत्वं वर्तते। तच्च समर्पकत्वं भवति उपास्यत्व सौकर्याय। अतएव अत्र प्रायशः उपास्य ब्रह्म एव मीमांस्यते। केषाञ्चित् मते उपास्य जिज्ञास्य ब्रह्म विषयकः विषयानि सूत्राणि ब्रह्मसूत्रे कानिचित् एव सन्ति। अतएव उपास्यत्वं संपूर्णं ब्रह्मसूत्रम् उपास्य ब्रह्म विषयं वर्तते इति केषाञ्चित् मतं विद्यते। माम् उपास्व इति इन्द्रः स्वात्मानं यथा ज्ञापयति यथा जानाति तादृशं तथा भूतम् उपास्व इति अस्य एतावता राद्धान्तितम्। सूत्रगतवामदेव ग्रहणमूलक्षणीकृत्य दृष्टान्तान्तरोपन्यासोऽयम्। अत्र एकस्तु दृष्टान्तः आसीत् इन्द्रः मामुपास्व। दृष्टान्तः शास्त्रदृष्ट्या तु उपदेशः वामदेववत्। तत्र वामदेवस्य अहं गर्भ एव सन् प्रपेदिरे वा। ये शुद्धः पाठः प्राप्तः न वा हेममणिजी? ये सर्च क्रियताम्। गर्भ एव सन् वामदेवः प्रपेदिरे प्रतिपेदिरे वा। प्रपेदिरे इति पाठः समीचीनं प्रतीयते। प्रपेदिरे गर्भ एव सन् वामदेवः प्रपेदिरे। गर्भ एव सन् वामदेवः प्रपेदिरे अहं मनुरभवम् अहं सूर्यः। तच्च सर्वात्मभावं प्राप्तस्य एव वामदेवस्य एवं विधः प्रतीतिः। तो तादृशः शास्त्रदृष्ट्या वामदेववत्। प्रकारान्तरेण सूत्रार्थम् आह अथवा अयमर्थः। तो अस्य द्वितीयम् उदाहरणम् अत्र प्रस्तूयते। मामुपास्व इति ब्रह्मदृष्ट्योपदेशः। यथा शान्ततज्जलानित्युपासीत तत्र उपासना नाम स्वात्माभेदेरभ्युपगम एव अत्र उपासना इत्यस्य अर्थः। तथा हि कृष्णादयोः अपि अर्जुनादीन् प्रति उपदिष्टवन्तः। तो अस्य कथं विद्या महायोगिन् त्वं सदा परिचिन्तयन् योगेश्वर ततो मे त्वं दर्शयात्मानमप्ययम्। एवमुक्त्वा ततो राजन् योगेश्वरो हरिः यत्र आह यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूति ध्रुवानीतिरमतिरमम इति गीतामनातासु कृष्णार्जुन संशयोक्ति कृष्णस्य ईश्वर विषय योगवत्वस्य प्रतिपादनत्वेन परं हि ब्रह्म कथितं योगयुक्तेन तन्मये इति अनुगीतारंभे
कृष्णैनैव शिवयोगम् आस्थाय मया गीतोपदेशः कृतः इति उक्तेन विभूत्यध्याये कृष्णेन आदित्यानामहं विष्णुरिति स्वपूर्व अवताररूपस्य इन्द्रस्य वृष्णीनां वासुदेवोऽस्मि इत्यस्य वा इत्यस्य च स्वविभूतिषु परिगणनपूर्वकं विश्वरूपाध्याये मयैवैते निहिता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् इत्यत्र इति विपक्षाणां प्रत्यक्षहननात् प्रागेव स्ववीर्यप्रभावनिहतत्वम् उपवर्ण्य समयान्तरे स्वरूपं मास्ति तेन मोक्षधर्मेषु पार्थं प्रत्येव निहतास्तु एव पूर्वं त्वं हतमानसि वै रिपून् अप्रमेयप्रभावत्वं देवदेवम् उमापतिं भजस्व नित्यं प्रयतो विश्वेशं हरमप्ययम् इति तेषां शिववीर्यप्रभावनिहतत्वोपदेशेन गीतासु अप्राकृतगुणचरितोपदेशस्य सर्वस्यापि पराहं भावगृहीत शिवविषयत्वस्य व्यक्तीकृतत्वेन च गीतायाः कार्थस्न्येन शिवविषयत्वस्य अवश्य अभ्युपगन्तव्यत्वात् च तस्मात् कृष्णस्य मन्मना भव इत्यादीनाम् अत्र एवं विधा ऊहा भवति। ये 31तमः तमं सूत्रं स्पष्टं भवति। शास्त्रदृष्ट्या उपदेशः वामदेववत्। क्यों जी शिवं मुनि कश्चित् किं सन्दिधित्सति प्रविवीक्षति किम्? अच्छा जी, जीव मुख्य प्राणलिंगात् न इति चेत न उपासात्रैविध्यादार्शितत्वात् इह तद्योगा। जीव मुख्य प्राणलिंगात् न अर्थात जीव मुख्य प्राणलिंगात् ये तत्र सर्वात्मभावः ब्रह्मभावः न भवति इति चेत न उपासना त्रैविध्यात् आश्रितत्वात् तत्र उपासनायाः त्रैविध्यात् हेतुः तत्र जीव प्राण शब्दवाचित्वं परमेश्वरस्य उपासना त्रैविध्यं जीव परमेश्वरस्य स्वरूपेण भोक्तृशरीरूपेण भोग्यरूपेण च उपासनं त्रिविधं विवक्षितम्। परमेश्वररूपेण परमेश्वरस्य स्वरूपेण भोक्तृरूपं भोग्यरूपं च उपासना त्रिविधं विवक्षितम्। तत्र केषाञ्चित् मते उपासना त्रैविध्यं प्रतीकोपासना अहङ्ग्रहोपासना और एक अपरः भवति त्रिप्रकारा उपासना भवति भोक्तृभोग्याश्रितत्वेन च तदुपपत्तेः। उपासना त्रैविध्यम भोक्तृरूपम भोग्यरूपम भोक्तृरूपम और भोक्तृभोग्य आश्रय रूपम इति सूत्रार्थः वर्तते। ब्रह्मज्ञानोपासनया ब्रह्मभावम् उपगतस्य विगलित जीवभावस्य तद्रूपदृष्ट्या स्वस्मिन् उपास्यत्व सर्वात्मभावोपदेशो युक्तः। ब्रह्मोपासनया ब्रह्मभावं विगलित जीवभावस्य ब्रह्मभावम् उपगतस्य जीवभावः नावशिष्यते तद्रूपदृष्ट्या स्वस्मिन् उपास्यत्व सर्वात्मभावोपदेशः युक्तः इति चेत् अत्र त्रिशीर्षाणं त्वष्टारमहमनम् अहनम् इत्यादि अस्मिन् शरीरे प्राणो वसति तावदायुः इत्यादौ जीवलिङ्गं मुख्यप्राणलिङ्गं च दृश्यते। ततो अयमुपदेशो न युक्ता इति चेत् नैवं वाच्यम्। एवमुपदेशः किम्? सर्वात्मभावत्वात् इन्द्रस्य उपास्यत्वम् न तु इन्द्रादिदेवताविशेषस्य उपास्यत्वम्। तो तत्र जीव मुख्य प्राणलिङ्गात् जीवरूपेण तत्र प्रदर्शित जीवभावः किम्? अहं त्रिशीर्षाणं त्वष्टारमहनं यावत् अस्मिन् शरीरे प्राणो वसति तावदायुः इत्यादिभिः प्राणात्मा तत्र इन्द्रः प्राणस्य अभिमानी अपि वर्तते
और अहम त्वष्टारमहं यद्वा अहमिन्द्रः अरुन्मुखानिति निशालाभिकेभ्यः प्रायच्छन् इत्यस्मिन् मन्त्रेऽपि इन्द्रस्य विज्ञापितजीवभावः न हि सर्वात्मभावं प्राप्तः कश्चित् कस्मैचित् हन्तुमिच्छति। कथं जी? सर्वात्मभावं यदीन्द्रः सर्वात्मभावं प्राप्तः एवं ब्रूयात् यदहं शालामुखेभ्यः इन्द्रियेभ्यः अहमिन्द्रः अरुन्मुखान् यतीन् शालावृकेभ्यः प्रायच्छन् इति प्रायच्छम् तत्र तत्रापि प्रज्ञापितजीवभावः एव अत्र विद्यते न तु सर्वात्मभावः। और प्राणः प्राणोऽस्मि प्राज्ञात्मा इत्यत्र यावद् अस्मिन् शरीरे प्राणो वसति तावदायुः प्राणः प्राणाभिमानी अपि इन्द्र एव वर्तते। जीव मुख्य प्राणलिंगात् च मुख्य प्राणलिंगात् यदि यदि शास्त्रदृष्ट्या तूपदेशो वामदेववत् इति सूत्रे प्रतिपादितं विश्वात्मभावेन वामदेवः यथा अहम मनुरभवम अहम सूर्यम इत्यादि प्रतीयति तस्यैव सर्वात्मभावं प्राप्तस्य वामदेवस्य उपास्यत्वं तद्वद् इन्द्रस्यापि सर्वात्म परमेश्वरभावं प्राप्तस्य उपास्यत्वम् इति चेत् तत्र जीवः अपि तत्र इन्द्रविषये जीवभावः अपि वर्तते। प्रज्ञातजीवभावः पुरा विवेचितं, मुख्यप्राणभावः अपि विवेचितं। शरीरे प्राणो वसि तावदायु इन्द्रः प्राणस्य अभिमानी देवता लिंगात् नेच्छेति जीवलिंगम मुख्य प्राणलिंगम च दृश्यते। अतः एव यत् भवता पुरा राद्धान्तितं तत्र यद्वा दृष्टान्ते वैषम्यम् अत्र आशंक्य अग्रिमं सूत्रं प्रवृत्तं चेत् न उपासात्रैविध्यात् आश्रितत्वात् हि तद्योगात्। यतो जीव प्राण शब्दवाच्यत्वं परमेश्वरस्य समुचितम् उपासना त्रैविध्यात् हेतोः अत्र परमेश्वरस्य स्वरूपेण भोक्तृरूपेण भोग्यरूपेण उपासना त्रिविधम्। भोक्तृ शरीरेण एकः, भोक्तृभोग्यरूपेण द्वितीयः, भोक्तृभोग्ययोः आश्रयरूपेण तृतीयम्। एवं त्रिविधम् उपासनं विवक्षितम् आत्मनः आत्मतया आश्रितत्वात् इह तद्योगात् इह तद्योगात् भोक्तृभोग्य आश्रितत्वेन च तदुपपत्तेः परमेश्वरस्य स्वरूपासनम् अविलम्बेन मुक्तिहेतुः। अन्यदपि द्वयं कालेन तस्मादेह परमेश्वरात्मकतया इन्द्रस्य उपासनसिद्धिः इति निर्णयः। तो पूर्वपक्षे यदाशंकितं प्राणलिंग और जीव इत्यादि विधाओ इत्यादि परोयम माम एवं उपास्व प्राणोस्मि प्राज्ञात्मा इत्यादि रूपेण इंद्रस्य प्राणरूपेण जीवरूपेण प्राणरूपेण और लिंग रूपेण यद्वा जीवरूपेण प्राणरूपेण वा इंद्रस्य उपास्यत्वम् अत्र अस्य अस्मिन् तात्पर्यं न तु इंद्रस्य सर्वात्मत्वं प्राप्तस्य इंद्रस्य सर्वात्मभावं प्राप्तस्य इंद्रस्य उपास्यत्वं तत् निषिध्यते चेत न उपासा त्रैविध्यात् आश्रितत्वादे तद्योगात्। तत्र जीवबुद्ध्या उपासना जीव प्रख्यात जीव भावस्य इंद्रस्य उपासना तच्च कश्चित् प्रयोजन विषय फलु प्रयोजनाय तस्य कश्चित् प्रयोजन विशेषाय प्रख्यात जीव भावस्य उपासना क्रियते। अहम त्रिशीर्षाणं त्वाष्टं महनम् अनेन प्रज्ञात जीव भावः लिंगम मुख्य प्राणः अस्मिन् शरीरे यावद्धि अस्मिन् शरीरे प्राणो वसति तावदायुः इत्यादौ जीवलिंगम मुख्य प्राणलिंगम च दृश्यते। अतएव तत् न जीवो प्राण शब्द वाच्यत्वं परमेश्वरस्य समुचितम्। अस्य शिवार्गमुनि दीपिका पठ्यते। प्राणो वा अहम अस्मि ऋष इति श्रुत्यन्तरम् इति शेषः। युक्त इति युक्तः
प्राणोस्मि ये तद्योगात् युक्त इति प्राणो वा अहम अस्मि ऋष इति हि श्रुत्यन्तर इति शेषः। प्राणा वै ऋषयः वेदारण्यके प्राणा वै ऋषयः तत्र रि गत्यर्थ धातुः प्राणा एव ऋषयः भवति। प्राणो वा अहम अस्मि ऋष इति श्रुत्यन्तर इति शेषः यद्वा उपास्यत्वं सार्वात्म्यं चेत् इन्द्र-वामदेव सम्बन्धिनोः प्राकृत प्रकृतयोरुपादानः तथा च ब्रह्मदृष्ट्या वामदेव सारवात्म्योपदेशवद् इन्द्रोपाख्यस् उपास्यत्वोपदेशो युक्तः इत्यर्थः। यद्यत्र त्वाष्टवधादि जीवमुख्यप्राणलिङ्गं न स्यादिति शेषः। यदि यत्र त्वाष्टवधादि जीवमुख्यप्राणलिङ्गं त्वाष्टवधादिना प्रज्ञापितजीवभावः और मुख्यप्राणलिङ्गत्वं यदि न स्यात् अस्ति तु अत्र स्यादित्याह। अत्र तु आश्रितत्वात् इह यतो हि अत्र भवति अत एव तत्र ब्रह्मदृष्ट्या वामदेववत् वामदेव सार्वात्म्योपदेशवद् इन्द्रस्य उपास्यते हेतोः युक्त एव। श्रवणम जी, क्यों शिवम त्रिपाठी जी? जी स्वामी चरण। यदि यत्र त्वाष्टवधादि जीव मुख्य प्राणलिंगम न सच जातम इत्यादौ आदिशब्देन नवाचं विजिज्ञासीत वक्तारं विद्यात् इत्यादिकम् इंद्रलिंग सहपाठाद विशेष पर्यवसायी जीव सामान्य लिंगम इदं शरीरं परिगृह्य उत्थापयति इत्यादि मुख्य प्राणलिंगम च गृह्यते। मुख्य प्राणलिंगम अपि मुख्य प्राण संबंध रूप जीव सामान्य लिंगोत्थापन द्वारा लिंगोत्थापन यदि जीवति प्राणस्य यत् चलनादिकं यद् भवति शयानः पुरुषः यदानीम् उत्तिष्ठति तत् प्राणकार्यम् एव। मुख्यप्राणलिङ्गम् अपि मुख्यप्राणसम्बन्धरूप जीवसामान्यलिङ्गोत्थापन द्वारा जीवविशेषपर्यवसायि। ननु प्राणश्रुतौ सत्यं किमिति मुख्यप्राणविषये लिङ्गान्वेषणम्। प्राणश्रुतिः सत्यां प्राणश्रुतिः वर्तते तो मुख्य प्राणविषये लिङ्गस्य अन्वेषणं किमर्थं क्रियते? ऐतरेयोपनिषत् त्वामेव विजानीयाम् इति पृष्टवन्तं विश्वामित्रं प्रति प्राणो वा अहम् अस्मि ऋष इति इन्द्रवाक्ये अहम् अस्मि ऋषि इति इन्द्रवाक्ये प्राणशब्दस्य प्राणस्त्वम् इत्यादि वाक्यशेषे सर्वात्मत्व प्रपञ्चानुसारेण ब्रह्म विषयत्वं दृष्टम्। तस्मात् सामान्यात् इयमपि प्राणश्रुति ब्रह्म विषया इति शंका स्यात्। तत्सामान्यादियमपि तत्सामान्यात् इयमपि तत्सामान्यात् जी प्राणशब्दस्य प्राणस्त्वम् अत्र अहम् अस्मि ऋष तत्र प्राणसामान्यात् तत्सामान्यात् प्राणसामान्यात् इयमपि प्राणश्रुतिः ब्रह्म विषया इति। यथा अन्यत्र श्रुत्यन्तरे प्राणश्रुतिः वर्तते मुख्यप्राणलिङ्गम् अपि मुख्यप्राण संबंध रूप जीव सामान्य लिंगोत्थापन द्वारा जीव विशेष पर्यवसायी प्राणश्रुतिः तथैव ऐत्तिरीय उपनिषदपि ऐत्तिरीयोपनिषदि तत्सामान्यात् तत्र प्राणशब्द सामान्यात् प्राणश्रुतौ सत्यां किमिति मुख्य प्राणविषये लिङ्गान्वेषणम् इति ऐत्तिरीयोपनिषदि यथा पृष्टवन्तं विश्वामित्रम् इति यो प्राणो वा अहमस्मि ऋष इतीन्द्रवाक्ये प्राणशब्दस्य प्राणत्वम् इत्यादि वाक्यशेषे सर्वात्मप्रपञ्चानुसारेण ब्रह्मविषयत्वम्। अच्छा, तदसामान्यात् ब्रह्मविषयत्वसामान्य न तु प्राणसामान्य ब्रह्मविषयत्वसामान्याद् इयमपि प्राणश्रुतिः ब्रह्मविषया इति शङ्का स्यात्। अतो यथा यनवां विजानीयात् इत्यन्तवाक्ये मामितीन्द्रविषयश्रुतौ सत्यामपि ब्रह्मधर्मभूमानम् अवलम्ब्य वामदेव सार्वात्म्योपदेशवत् ब्रह्मदृष्ट्या माम् उपदेश ब्रह्मदृष्ट्या माम् इति उपदेश इति शङ्कावारणाय माम् इति इत्यस्य इन्द्रविषयत्वम् उपपादयितुं तद्वाक्यशेषत्वार्श्ववधादिलिङ्गोपन्यासः।
भुवनम् जी। एवं एवं तद्भूमानम् अवलम्ब्य प्राणो वा अहम् अस्मि ऋषि इत्यत्र प्राणशब्दवत् प्राणोऽस्मि प्रज्ञात्मा तं ममायुः अमृतम् उपास्व इत्यत्रापि ब्रह्मपरः प्राणशब्द इति शङ्कावारणाय तत्र प्राणश्रुतेः मुख्यप्राणविषयत्वम् उपपादयितुमेव तद्वाक्यशेषगतप्राणलिङ्गोपन्यासः। तेन अयं सम्पन्न तेन जी तेन अयम् अर्थः सम्पन्नः। प्रकरणोपक्रमो उपक्रमोपसंहारगतत्वेन दूरवर्तिभ्यो ब्रह्मलिङ्गेभ्यो मामित्यस्य इन्द्रपरत्वस्पष्टीकरणार्थं प्रवृत्तानां तद्वाक्यशेषत्वाष्ट्रवधादिलिङ्गानां प्राणशब्दस्य ब्रह्मलिङ्गानाम् अन्यथा नीयत्वान् मामित्यस्य प्राणशब्दस्य च ब्रह्मविषयत्वम् अभ्युपगम्य तदुपासना तदुपासनोपदेश इत्युक्तम् अयुक्तम् इति एवं सौत्रशङ्काभाव्य भागं व्याख्याय परिहारभागं व्यापष्टि श्रौत्रशङ्काभागं सूत्रे द्विधा भागः कल्प्यते। जी जीवमुख्यप्राणलिङ्गात् न इति चेत् न इति चेत् इति यावत् सौत्रशङ्काभागः इति जी चेत् न उपासात्रैविध्यात् आश्रितत्वादिह तद्योगात् इति समाधानभागः। जी जी ब्रह्मजीव मुख्यप्राणलिङ्गानां विरोधे हि प्रबलजीवमुख्यप्राणलिङ्गविरोधात् लिङ्गौ अवगमितं माम् इति जीवशब्दस्य प्राणशब्दस्य च परमेश्वरपरत्वं त्यक्तव्यम्। त्यक्तव्यम्। नास्ति तेषां विरोधः। वेदान्तेषु विधीयमाना ब्रह्मण उपासना क्वचित् स्वधर्मविशिष्टत्वेन यथा सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र क्वचित् चेतनधर्मविशिष्टत्वेन यथा तानि एव आनुविनश्यति न प्रेत्य संज्ञास्ति इत्यत्र क्वचित् चेतनधर्मविशिष्टत्वेन यथा पुरुषेन्तः प्रतिष्ठं वेदे इत्यत्र इत्यत्रैव उपासना तानि एव अनुविनश्यति न प्रेत्य संज्ञा अस्ति। तत्र वेदान्तेषु विधीयमाना ब्रह्मण उपासना क्वचित् धर्मविशिष्टत्वेन ब्रह्म उपासना कथं भवति? सत्यं ज्ञानमनन्तं ब्रह्म, सत्यं ज्ञान स्वरूपलक्षणया सत्यं ज्ञानमनन्तं ब्रह्म इति उपासना कथं भवति? जी धर्मविशिष्टत्वेन, स्वधर्मविशिष्टत्वेन। और अन्यत्र ब्रह्म इत्यत्र क्वचित् चेतनधर्मविशिष्टत्वेन तानि एव अनुविनश्यति न प्रेत्य संज्ञास्ति इत्यत्र क्वचित् अचेतनधर्मविशिष्टत्वेन। यतोहि एतेषां मते प्रपञ्चस्य जडाजडस्वभावत्वं चिज्जडस्वभावत्वम् एव तावत् प्रतिपादनीयम्। अतैव वेदान्तेभ्यः यः उपास्य ब्रह्म, वेदान्तेषु विधीयमान ब्रह्मण उपासना क्वचित् चैतन्यप्रामुख्येन भवति। धर्मविशिष्टत्वेन सत्यज्ञानमनन्तं ब्रह्म इत्यादिभिः क्वचित् क्वचित् चैतन्यधर्मविशिष्टेत्वेन यथा तानि एव अनुविनश्यति न प्रेत्य संज्ञास्ति इत्यत्र क्वचित् अचेतनधर्मविशिष्टत्वेन यो पुरुषे प्रतिष्ठन् वेद इति अत्र इति एवम् उपासनात्रैविध्यसद्भावात् एतद् अत्र परत्वेन उपासनात्रैविध्यात् इति सूत्रपदं व्याचष्टे जीवो यतो जीव इति। मध्ये किमपि अवशिष्टम् अस्ति स्वामिजि। नैव वाच्यम् इत्यादिना एव सौत्रशङ्काभागः स्पष्टं, परिहारभागश्च स्पष्टं। ब्रह्मजीव मुख्यप्राणलिङ्गानां विरोधे यत्र ब्रह्मजीव मुख्यप्राण इति लिङ्गानां तत्र ब्रह्मणः जीवलिङ्ग मुख्यप्राणलिङ्गयोर्विरोधे सति प्रबलजीव मुख्यप्राणलिङ्गविरोधात् प्रबलजीव मुख्यप्राण तत्र ब्रह्मजीव लिङ्गे तत्र विरोधः भवति जीवमुख्यप्राणलिङ्गात्। तो प्रबलजीव मुख्यप्राणलिङ्गविरोधः ब्रह्मलिङ्गावगमितं मामिति जीवशब्दस्य प्राणशब्दस्य परमेश्वरत्वं त्यक्तव्यम्।
माम् उपास्व इत्यस्मिन् मामपदः मामिति जीवशब्दस्य प्राणशब्दस्य च परमेश्वरत्वं त्यक्तव्यं नास्ति तेषां विरोधः। वेदान्तेषु विधीयमान ब्रह्मण उपासना तत्र न तु जीवशब्दः त्यक्तव्यः न तु प्राणशब्दस्य परमेश्वरत्वं त्यक्तव्यः यतोहि उभयोः विरोधः नास्ति। वेदान्तेषु विधीयमान ब्रह्मण उपासना क्वचित् स्वधर्मविशिष्टत्वेन यथा सत्यज्ञानमनन्तं ब्रह्म अन्यत्र चेतनधर्मविशिष्टत्वेन यथा तान्येव अनुविनश्यति न प्रेत्य संज्ञास्ति इत्यत्र क्वचित् अचेतनधर्मविशिष्टत्वेन यथा पुरुषे अन्तःप्रतिष्ठितं वेद इत्यत्र एवं उपासनात्रैविध्यम त्रिप्रकारा उपासना भोक्तृरूपेण भोग्यरूपेण त्रिविधम और भोक्तृभोग्य किम आधार भोक्तृभोग्ययोः आश्रयत्वेन ये त्रिविधा उपासना यत् भाष्ये श्रीकण्ठ भाष्ये लिखितं तत्र किं नाम अपय्यदीक्षितः शिवार्गमणिदीपिकायां त्रिप्रकारम् उपासनाम् एवं विधम् इति प्रतिपादयति। प्रथमा भवति कथं वेदांत धर्मविशिष्टत्वेन, द्वितीयः चेतनधर्मविशिष्टत्वेन, स्वधर्मविशिष्टत्वेन एका उपासना, द्वितीयः भवति चेतनधर्मविशिष्टत्वेन तृतीया और अचेतनधर्मविशिष्टत्वेन तृतीया। एवं भवति उपासना त्रैविध्ये उपासना त्रैविध्यात्। स्पष्टं? जी स्वामी जी। अस्त्वन्यत्र त्रिविधोपासना दर्शनं प्रकृते किमायातम् इत्याकाङ्क्षायाम् अत्रापि। तो अन्यत्र शास्त्रान्तरेषु उपासनायाः त्रैविध्यं भवतु नाम अत्र अस्य प्रसङ्गः कुतस्मादापतितम् किमस्य अस्त्वन्यत्र त्रिविधोपासनदर्शनं प्रकृते किमापततम् इत्याशङ्कायाम् अपि अत्रापि त्रिविधोपासनस्य विवक्षितत्वात् इति एतदर्थेन आशितत्वादिह एक इति सूत्रपदस्य अत्र परमेश्वर इति। क्वचित् कति विधा भवति उपासना? त्रिविधा स्वामी जी। नहीं अत्र तु त्रैविध्यम् एतु भोगाश्रयत्वेन भोक्तृशरीरेण भोग्यरूपेण उभयोर आश्रयरूपेण और क्वचित् स्वधर्मविशिष्टत्वेन और चेतनधर्मविशिष्टत्वेन और अचेतनधर्मविशिष्ट एवं प्रतीकोपासना अहंग्रहोपासना एक अपरा भवति उपासना। जी प्रतीकोपासना अहंग्रहोपासना एकः अपरापि उपासना भवति इदानीं न स्फुरति। उपासना त्रैविध्यम् इत्यस्य कैश्चित् एवं विधोऽपि अर्थः कृतः। जी। ननु ब्रह्मैव मुख्यप्राणाच्छाः पठ्यताम्। ननु ब्रह्मजीव मुख्य प्राण धर्म विशिष्ट विषयम् एकम उपासनम इह विवक्षितम् तत्तद् विशिष्ट विषयाणि त्रीणि उपासनानि वा। उपासनानि वा अत इदानीं शङ्का भवति ब्रह्म उपासना जीव उपासना मुख्यप्राणधर्म विशिष्ट उपासना ये त्रिविधा वर्तते यद्वा एकस्य एव तत्र विशिष्ट विषयाणि एकम् उपासनं वा अत्र विवक्षितम्। एवं एक एव उपासना इति पक्षः निराकृत्य तदनन्तरं तस्य इदानीं तस्य त्रयाणाम् उपासनात्रैविध्यं साध्यते। एकविषयत्वम् उपासनानां त्रिविधानाम् उपासनानाम् एकविषयत्वं प्रतिपाद्य एतेषाम् एकत्वं निराकृत्य त्रैविध्यम् एव तावत् प्रतिपाद्यते। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। किञ्चित् चित्रचन्द्रिका अवलोक्यते। जी योन्यः भवन्ति द्वितीक्रमम् अस्माकं गुरुपूजास्तवने किं वर्तते श्रीनाथादिगुरुत्रयं गणपतिं पीठत्रयं भैरवं सिद्धौघं बटुकत्रयं पदयुगं द्वितीक्रमं मण्डलम् वीरान् द्यष्ट चतुष्कषष्टिनवकं वीरावली पंचकं श्रीमन्मालिनी मंत्रराज सहितं वंदे गुरोर्मण्डले। गुरूणां मण्डले किं किं भवति?
श्रीनाथादिगुरुत्रयं श्रीनाथः और अपरः भवति उडीशानन्दनाथः षष्ठीशानन्दनाथः मित्रेशानन्दनाथः श्रीनाथः भवति कृतयुगे उड्डीशानन्दनाथः भवति त्रेतायां षष्ठीशानन्दनाथः भवति द्वापरे मित्रेशानन्दनाथः भवति कलौ श्रीनाथादिगुरुत्रयम् अत्र द्वितीयक्रमं मण्डलं द्वितीयक्रमं भवति शङ्खयोनि शङ्खदूतरी अम्बा और पद्मयोनिः ये पंचविधा दूतर्यः भवन्ति दूतिः कपालशूलधारिणी स्तुवे तदीय दूतिका ये भगवत्याः दूताः यथा राज्ञां चार दूताः भवन्ति राजप्रभृतीनां राज्ञां दूताः भवन्ति एवमेव भगवत्याः अपि दूतर्यः भवन्ति सा दूतर्यः बहुविधाः तासां अस्माकं क्रमे पञ्च एव दूतर्यः सन्ति शङ्खयोन्यम्बा पद्मयोन्यम्बा और अन्यः अपि दिव्ययोन्यम्बा दिव्ययोनिः और पंचयोनि परिरब्ध स्पर्श योनिः सिद्धगाढ परिरब्ध विग्रह तत्र सिद्धानां दूतीनां तत्र भवति संघट्टः दूतर्यः अत्र भवति संहारावस्था शक्तेः स्वभावः क्रमशून्यत्वात् सर्गस्तु तस्याः न स्वभावः सक्रमत्वात् यदि एवं ब्रूयात् संहारावस्थायां अक्रमः भवति शक्तेः स्वभावः अक्रमः क्रमशून्यं तो सृष्टिः तस्याः न स्वभावः सक्रमत्वात् तो आगम सिद्धांतम ये केवलम एतेषामेव आगम सिद्ध यद्यपि माहेश्वराभिनवगुप्तस्तु सृष्टिः ततः सृष्टिं यजेत् धीरः इति पराधीशिकायां सृष्टेः एव प्रामुख्यं वर्तते माहेश्वराभिनवगुप्तरीत्या सृष्टेरेव प्रामुख्यम् और अनुग्रह कृत्यस्य सृष्टेः अन्वयत्वम् अभीष्टम् किन्तु सर्गस्तु तस्याः न स्वभावः स्वभावः सक्रमत्वात् सर्गः शक्तेः स्वभावः नास्ति स्वभावतः ही शक्तिः अक्रमः क्रमवर्ज्यः क्रमातीता इति इमम् आगमसिद्धान्तम् उपदर्शयन् स्तौति निस्तरङ्गजलधिक्रमा स्थिता तरंगजलधिग्रमा स्थिता कालधाम्नि तव भेदघस्मरे कालिधाम्नि तव भेदघस्मरे दिव्ययोनिरिह स्वस्वरूपिणी दिव्ययोनिरिहस्वरूपिणी स्वभाव उदय परस्तव निस्वभाव उदयः परस्तव तो दिव्ययोनिः किं वर्तते दिव्ययोनिः शङ्खयोनिः कालयोनिः पद्मयोनिः तत् सर्वं भगवत्याः दूतर्यः पंचविधा दूतर्यः योनिपञ्चकात् उत्तरा सा वृत्तयः एव योनि इति पदेन उपलक्षिता अथ उत्तरा योनिपञ्चकात् उत्तरा या वृत्तिः योनिपञ्चकं तत्र पुरा पृथिव्या अपतेजो वायु आकाश इत्यादीनाम् अस्मदादयस्तु आद्यायाः विग्रहे अभ्यन्तरे यद् पञ्चत्रिकोणाः निर्मीयन्ते एकस्य अभ्यन्तरे अन्यं त्रिकोणं दत्वा पञ्चविध त्रिकोणपञ्चकं यद्भवति तस्यैव नाम पञ्चयोनि योनिपञ्चकम् योनिपञ्चकादुत्तराया वृत्तिः या परिणामस्त्वया धृता सा शङ्खयोनिः उपर्युक्तस्य योनेः उत्तरवर्तिनी अर्थात या पूर्वोल्लिखितात् योनिपञ्चकात् अतीता या योनिः या वृत्तिः परिणामः त्वया धृता तस्य नाम शङ्खयोनिः शङ्खोपलक्षिता योनिः तत्र शङ्खयोनिः भवति शङ्खसदृशं शङ्खस्य तत्र माङ्गल्यात्मकत्वात् शङ्खस्य और स्थितिकारणभूता विष्णुरूपा सा शङ्खयोनिः वृत्तिरम्ब तव यत्तु चर्वणं तदनन्तरं यत् चर्वणं भवति अलङ्ग्रासात् पूर्वं
और उद्यमावभासन अवभासनं तव पुरा एकवारं प्रोक्तं न वा? स्वामीजीर्ण पूर्वतमे श्लोके न स्मर्यते तत्र इति अवभासनं तव तत्र आसीत् अवभासनम् उद्योगः अस्मादपि पूर्वम् उद्योगः तदनन्तरम् अवभासनं तदनन्तरं चरवणं चरवणं वृत्तिरम्ब तव यत्तु चरवणं कालविग्रहविलासनं पुनः यथा कालः सर्वं भक्षयति कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः इति शङ्खयोनिवाच्यः भगवान् विष्णुरपि चरवणं वृत्तिः तत् पुनः तत्तु कालविग्रहविलासनं कालस्य यो विग्रहः शरीरं तस्य विलासनं विलासानुकूलो व्यापारः तत्र काल तत्र ग्रसनं नाम चर्वणं ग्रसनानन्तरं चर्वणम् अर्थात् तस्य विमर्शः एव चर्वणम् विमर्शः और प्रपञ्चस्य कवलीकारः चर्वणं कवलीकारात् प्रागवस्था चर्वणम् और रक्तिः अवभासनम् आस्वादनादिवत् तत्र भवति विलासः तस्य अनुकूलो व्यापारः चर्वणम् एतेन रुद्ररूपेण संहारकर्तृत्वं दर्शितम् पद्मयोनिः रुद्ररूपेण उत्तरा धृतिः वृत्तिरम्ब प्रथमा शङ्खयोनिः विष्णुसम्बन्धिनी रुद्रसम्बन्धिनी चर्वणम् इत्यनेन कालविग्रहविलासनं रूपिणी द्वितीया तस्य अस्य योनेः अविधानम् अत्र न लिखितम् चर्वणवृत्तिः कालस्य विग्रह तस्य विलासनं विलासानुकूलो व्यापारः रुद्ररूपिणी संहार किञ्चिते तवैव विकस्वरा स्थूला पद्मयोनिरपि पद्मोपलक्षिता हिरण्यगर्भरूपा शङ्खयोनिः पद्मयोनिः हिरण्यगर्भरूपा सर्गकारिणी भूता योनिः एतेन हिरण्यगर्भरूपेण सर्गकर्तृत्वम् संहारावस्था शक्तेः स्वभावः क्रमशून्यत्वात् सर्गस्तु तस्या न स्वभावः सक्रमत्वात् यदि इमम् आगमसिद्धान्तम् उपदर्शयन् स्तौति निस्तरङ्गजलधिक्रमा स्थिता कालिधाम्नि तव भेदघस्मरे कालिधाम्नि तव भेदघस्मरे दिव्ययोनिरिह स्वस्वरूपिणी दिव्ययोनिरिह सस्वरूपिणी स्वभाव उदय परस्तव निःस्वभावोदया परस्तव शङ्खयोनिः और पद्मयोनिः तदनन्तरं पद्मयोनिः हिरण्यगर्भाख्यः तदनन्तरं दिव्ययोनिः दिव्ययोनिः कीदृशी भवति पञ्चयोनिषु योनीनाम् अभिधानानि पञ्चयोनीनां योनिभिः उपलक्षितस्य विष्णोः रुद्रस्य हिरण्यगर्भस्य तत्र योनि इति रूपेण निर्देशः इदानीं दिव्ययोनेः वृत्तान्तं निस्तरङ्गजलधिक्रमा स्थिता यथा निस्तरङ्गजलधि रूपेण स्थिता हे तव धामनि भेदघस्मरे भेदः भवति तरङ्ग एव भेदः तरङ्ग बुद्बुदादिरूपेण यत् सुषुक्षोन्मेषः भवति भेदः मायायाः ऊर्मयः भवन्ति भेदः भिन्नभेद्यप्रताप्त्वं अश्नाति मायया भिन्नवेद्य प्रथा प्रसरति और कालिधामनि भिन्न भेद प्रथायाः भक्षणं क्रियते भिन्न भेद घस्मरे सम्बुध्यन्तं घस्मरा इति अस्य कः आसीत् टीका क्रमप्रकाशिकाकारं मते घस्मरा इति पाठः समीचीनं घस्मरे इति घस्मरि इति भवितव्यं घस्मरि इति सम्बुध्यन्तं दिव्यनो योनिरिह स्वस्वरूपिणी स्वयं भगवत्याः रूपभूता स्वस्वरूपभूता दिव्ययोनि निस्वभाव उदयः परस्तव तव परः उदयः निस्वभाव तत्र स्वभावातीतं निस्वभाव नाम अक्रम शिवे शिवसामरस्यावस्थायां तस्य शक्तिभावः इदानीं वियति निस्वभावस्य यत्र परः निस्वभावः यत्र उदेति तद्भवति दिव्ययोनिः हे काली यह जगति भेदघस्मरे भेदानां सर्गावस्थायां त्वत्तो विद्यमानानां विभज्यमानानां परस्परं व्यावृत्तानां सर्वेषां भावानां घस्मरे भक्षके
भक्षिगे तव धाम्नि स्वस्वरूपिणी चिदगगनरूपा निस्तरङ्गजलधिक्रमा निस्तरङ्गो यो जलधिः तस्य क्रमः सादृश्यं यस्यां सा तथा भूता शान्तसमुद्रसदृशी दिव्ययोनिर्भवति प्रागुक्तयोनिपञ्चकयोनित्रयो भयविलक्षणत्वात् योनिपञ्चकं योनिपञ्चकं पृथिव्यप्तेजवायु आकाशादि योनित्रय पद्मयोनिः शङ्खयोनिः रुद्रयोनिः पद्मयोनिः पद्मयोनिः हिरण्यगर्भ रुद्रयोनिः इति पृथक्तया न विशिंशिता तो रुद्रयोनि एव तावत् स्यात् तो योनित्रय योनिपञ्चक योनित्रय उभयविलक्षणत्वात् दिव्य अलौकिक योनिर् या महती योनिः इति प्राग् व्यवदिष्टा सा स्थिता यस्तु तव परः संहारावस्थातो अन्य उदयः सर्गरूपेण आविर्भावः स निस्वभावः निस्वभावः यद्यस्य स्वभाव एव नास्ति देवस्यैष स्वभावोऽयम् आप्तकामस्य का स्प्रियः दैवस्य स्वप्रकाशात्मनः परमेश्वरस्य स्वभाव एव शक्तिसंवलितः सन् संविदः स्फुरत्तात्मकतया जगतः सुशिक्षोन्मेषः भवति संविदात्मनः स्वप्रकाशस्य स्वप्रकाशात्मनः परमेश्वरस्य स्वभावः देवस्यैष स्वभावोऽयं तत्र यदि यदानीं भगवति सदा परमेश्वराकारे ध्यान मीलितलोचन यदानीं स्वयं आत्मनः शिवाभेदेन विमर्शः भगवत्या भवति तदानीं भगवत्याः निस्वभावः उदयः भवति परमः स्वभावः यत्र स्वस्वभावः तत्र विद्यते स्वभावः नाम इच्छाशक्तिः तस्य अवान्तरज्ञानेच्छा क्रिया चित्परा इत्यादि रूपेण यः प्रसरः येषां सर्वेषाम् अभेदः तेषाम् अन्योन्यभेदः और इच्छा स्वातन्त्र्यशक्तिः परमेश्वरेण अभेदे सति स्वभावः न भवति स्वभावात् निर्गतो बहिर्गतः सक्रमत्वम् यस्तु तव परः संहारावस्थातो अन्यः उदयः सर्गरूपेण आविर्भावः स निस्व अस्य परः नाम संहारावस्था व्यतिरिक्तः अन्यः यः सर्गरूपेण भवत्या आविर्भावः व्याख्यात्रिणा अस्य किञ्चित् अस्य अन्यथा एव अर्थः कृतः अन्यथा अर्थः नाम अन्यथा एव व्याख्याकं स्वभावात् निर्गतो बहिर्गतः सक्रमत्वात् तद् भवति निस्वभावः और स्वभावः भवति भगवत्याः सशिक्षोन्मेषः तत्तु निसर्गतः एव भवति निस्तरङ्गे जलधिरूपे परमेश्वरे यः सशिक्षोन्मेषः स भवति शक्तिः स्वभावः और यः तस्य संहारक्रमेण सर्गरूपेण आविर्भाव तस्य नाम भवति निस्वभावः श्रवणं जी स्वामीकरण अस्य अर्थः स्पष्टं भवति न वा स्पष्टं भवति स्वामीकरण पञ्चसूक्ष्मः भूतानि पञ्चयोनयः ताश्च पञ्चीकरणप्रक्रियया स्थूलतामापन्ना ब्रह्माण्डादि भौतिकसृष्टिं विदधते पञ्चसूक्ष्मभूतानि शब्दस्पर्शरूपरसगन्धादीनां ये पंचीकरण प्रक्रियायां सर्वादो वर्तते विद्याशबलं ब्रह्म ब्रह्मणोऽव्यक्तम् अव्यक्तात् महतो अहङ्कारः अहङ्कारात् पंच महाभूतानि पंचतन्मात्राणि पंचतन्मात्रेभ्यः अखिलं जगत् पंचमहाभूतानि पंचमहाभूतेभ्यः अखिलं जगत्वा इति पाठवेदः तो पंचमहाभूतानि पञ्चयोनयः ताश्च पंचीकरणप्रक्रियया स्थूलतामापन्नः पंचीकरणेन एकैकस्य मुख्यं भागं विहाय अन्यस्य अन्यं भागं चतुर्था विभज्य सर्वेषां चतुर्था विभक्तस्य चतुर्था विभक्तं भागम् अवशिष्टेषु एकैकेन संयोज्य भवति पंचीकरणं तेन स्थूलताम् आपन्ना ब्रह्माण्डादि भौतिकसृष्टिं विदधते भूतसूक्ष्मपञ्चकसद्भावे मानं च सिद्धानुभव एव भूतसूक्ष्मपञ्चकसद्भावे मानं किं भवति सिद्धानाम् अनुभवः ये भूतपञ्चक सूक्ष्मपञ्चक सद्भावः भवति न वा इत्यत्र सिद्धानाम् एव सिद्ध आगमे आप्तवाक्यं सिद्धानाम् अनुभवः अपि प्रमाणत्वेन स्वीक्रियते सिद्धानाम् अनुभव एव इत्येवं सर्गप्रकारम् उपदर्शयन् तादृशसर्गस्य परमकारणत्वेन अम्बां स्तौति स्वस्वरूपमय विश्वमूर्तिदृक्
स्वरूपमय विश्वमूर्तिर्दृक् सिद्धगाढ़ परिरब्ध विग्रह सिद्धगाढ़ परिरब्ध विग्रह परशमूर्तिमधिरुह्य पंचये ते परसमूर्तिमधिरुह्य पंचते योनयो विदित सृष्टिमण्डलाः योनयो विदित सृष्टिमण्डला पंचयोनयः पंचसिद्धाः तत्र स्वस्वरूपमय विश्वमूर्तिं सिद्धगाढ़ सिद्धेभ्यः योनीनां दूतरी पद्मिनी शंखिनी और इत्यादि नाम दिव्य योनीनां तत्तत् सिद्धेभ्यः परिश्लिष्ट विग्रह या स्पर्शादि मूर्ति मधिरुह्य ये या ते पंचयोनयो ते ताभिः सृष्टिमण्डलः हर्यते सृष्टिमण्डलः शब्दस्पर्शरूपरसगन्धादि रूपेण ताः सृष्टिमण्डलं विधृतं विधृतसृष्टिमण्डलाः यैः ता भवन्ति पंचयोनयः कीदृशाः सिद्धगाढपरिरब्धविग्रहाः सिद्धेभ्यः गाढं दृढम् आश्लिष्टाः पंचयोनयः और सिद्धेभ्यश्च पंच सिद्धेभ्यः समाश्लिष्टा पंचयोन्यः संपूर्णं विश्वं धारयन्ति अर्थात सिद्ध तत्र स्थिति हेतुभूताः भवन्ति। अस्य व्याख्यां विचारयिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासे। श्री गुरुभ्यो नमः। राजी नमोनारायण आवाय शर्मा जी जी स्वामी वरा जी और नवरात्रो भवतां क्वचित् भरणी वर्तते क्वचित् पाठ अनुष्ठानं भविष्यति नैव भविष्यति स्वामी वरा अपराः तो तत्र भवता स्ववयस्येन साकं नवरात्रौ अत्र उपस्थेयम् जी स्वामी जी श्रवणं जी त्रिभिः मिलित्वा त्रिः कृत्वा नवावृत्तया सप्तशत्या करणीय। जी हम ये दिवाकर महाभागा दिवाकर जी प्रणम्यन्ते स्वामी जी। नारायण तो ईशां कृते आज्ञा वर्तते नवरात्रौ अत्रैव स्थास्यन्ति दिनत्रयं नवदिनं यावत्। भक्तां यादृशी आज्ञा स्वामी जी। अच्छा श्रवणम् अच्छा नारायण प्रणाम गुरु।